ओम शुभ मुहूर्तं क्षेमं कल्याणं आरोग्यमैश्वर्यं निर्विघ्नेन शुभं भवतु शुभं भवतु। आदौ यजमानकाले स्वस्ति मङ्गलद्रियं कुर्यात्। ओम स्वस्ति स्त्रियाविना साख्या धर्मकल्याणवृद्धिदां विनायकं प्रियानित्यं त्वां च स्वस्तिं कुर्वन्तनः नारदाद्यार्षिगणाः एकान्यैकतपोदनां भवन्तु यजमानस्य आशीर्वादपरायणां यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितं परमैश्वर्यमुकुलं प्राप्स्यसे भूतले पुमान्। आदौ आचम्य प्रणानाम्य नीचे हाथ द्विकर्मणां हस्तं प्रक्षाल्य प्रणवगज्जलपिजवानो ह्रीं केशवाय नमः स्वाहा ह्रीं नारायणाय नमः स्वाहा ओम ह्रीं माधवाय नमः स्वाहा। चौथी बार हाथ द्विकर्मणां नीचे हस्तं प्रक्षाल्य एक आचमनी जल पकड़ी राखવાનું। ओम चिद्रविष्णुधावारो नक्षत्रं विष्णुरेव च योगश्च करणं देव सर्वं विष्णुर्मयं जगत्। तत्राद्य महामङ्गल्ये प्रदे मासोत्तमे मासे पुण्यपवित्रमासे आश्विनमासे शुभे शुक्लपक्षे तृतीयायां तिथौ वारश्रेष्ठः मन्दवासरे विक्रम संवत् 2080 राक्षसनाम संवत्सरे दक्षिणायने शरदऋतौ स्वाति नक्षत्रे निस्तुम्भयोगे तैतिलकरणे कन्या राशिस्थिते सूर्ये तुला राशिस्थिते चंद्रे शेषेषु ग्रहेषु यथा यथं राशिस्थानसंस्तु एवं गुरुविशेषणविशिष्टायां शिवपुण्यगोत्रोच्चारः ब्रह्मादि काश्यपगोत्रोत्पन्नः वेदशाखा प्रवरहितस्य अटक कई છે તમારી पटेल वटंकदारिणः अपना पिताजीનું નામ કનુભાઈ આત્મજઃ આપનું નામ વિશાલભાઈ સપત્તિ યજમાનો અહમ બોલિયાપ્પાનું મમ સ્વ કુટુંબસ્ય અભ્યુદયાર્થમ સુખ સંપત્તિ પ્રાપ્ત્યર્થમ